विषय न्याय दर्शन कक्षा कनिष्ठोपाध्याय दर्शन शास्त्र से परिचय प्रस्तुतकर्ता डॉक्टर दीपक शर्मा प्राध्यापक राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय जयपुर। कनिष्ठोपाध्याय कक्षायां सर्वेषां स्वागतम। अद्य वयं न्याय दर्शन विषये अध्ययनं करिष्यामः। न्याय दर्शनं नवमो अध्यायः। वैदिक दर्शनेषु न्याय शास्त्रस्यापि गणना विधीयते। प्राचीनैरपि उक्तं यत् आन्वीक्षिकी सर्वासां विद्यानां मूलमस्ति। काव्य मीमांसाया लेखक राजशेखरोपि कौटिल्यसम्मतान् विद्याभेदान् आन्वीक्षिकी त्रयी वार्ता दण्डनीति संज्ञाभिरभिहितवान् स्वयं कौटिल्य आन्वीक्षिकीं सर्वासां विद्यानां प्रदीपभूतां सर्वेषां कार्याणां उपायरूपां सर्वेषां धर्माणां आश्रयरूपां च प्रतिपादितवान्। फलतः विद्याया आन्वीक्षिकी इत्याख्य रूपं स्वरूपं न्यायशास्त्रस्य प्रतिपादनाय परमोपयोगी अस्ति। प्रमाणै पदार्थानां परीक्षणं न्याय उच्यते। प्रमाणै अर्थपरीक्षणं न्याय इति उच्यते। एवञ्चेत् न्यायविद्यायाः प्रतिपादनमेव न्यायदर्शनस्य प्रयोजनम् अस्ति। केषाञ्चन विदुषां मतानुसारेण न्यायशास्त्रे अनुमानस्य प्राधान्यम् अस्ति। अत एव पञ्चावयववाक्यं न्यायः इत्यपि उक्तिर्व्यवहृता दृश्यते। तेन सिद्ध्यति यत् न्यायशास्त्रे अनुमानस्य विश्लेषणं सर्वाधिक महत्वपूर्णम् अस्ति। आन्वीक्षिकी न्यायेन कथं साम्यम् आदत्ते इत्यस्मिन् सन्दर्भे इदं वक्तुं शक्यते यत् प्रत्यक्षदृष्टानां शास्त्रश्रुतानां च विषयाणां तात्विकस्वरूपस्य ज्ञापयित्री विद्या आन्वीक्षिकी भवति। व्युत्पत्त्यनुसारं तु प्रत्यक्षागमाभ्याम् ईक्षितस्य अन्वीक्षणं यस्यां सा आन्वीक्षिकी इति स्वीक्रियते। न्यायस्य प्रतिपाद्यमपि एवं विधम् एवास्ति। अतः उभयो साम्यम् अस्ति। न्यायविद्यायाः मूलस्रोतांसि कालनिर्णयस्य दृष्ट्या इदं तु संभवं नास्ति यत् अमुककालस्य शास्त्रस्योत्पत्तिसंजाता। किन्तु उपनिषत्सु विशेषतो बृहदारण्यके स्मृतिर्ज्ञानचर्चायां तर्कस्यो उपस्थापना दृश्यते। तेन अनुमीयते यत् उपनिषत्कालात् पूर्वमेव न्यायस्य प्रारंभिकं स्वरूपं तर्करूपेण वाद विद्यारूपेण वा समुद्भूतम्। आत्मा वा अरे द्रष्टव्यः श्रोतव्यो मन्तव्यो निधिध्यासितव्यः द्वारा श्रवणेन सह मननस्यापि उपदेशो विहितः। मननं पुनः तर्कानुकूलम् उपयोगि भवितुं शक्नोति। न्यायशास्त्रे कार्यकारणभावः। न्यायशास्त्रे कारणात् कार्यस्य उत्पत्तिरभिमतास्ति। एवं चेत् कार्यं कारणात् सर्वथा भिन्नं वर्तते। कार्योत्पत्ते पूर्वं कारणस्य प्राग्भावो भवति। यद्यपि कार्यं स्वकारणे समवायसम्बन्धेन तिष्ठति तथापि कार्यकारणयो अयं सम्बन्धः न्यायशास्त्रीयदृष्टिकोणेन स्वाभाविको विद्यते। अस्य तात्पर्यम् इदमस्ति यत् कार्यं स्वसमवायिकारणात् पृथक् अस्ति। अतः न्यायशास्त्रे अयं सिद्धान्तः असत्कार्यवादः इति उच्यते। न्यायमतेन कारणं कार्यात् पूर्वम् अवश्यमेव विद्यमानं भवति। किन्तु कार्यं तु सर्वदैव कारणात् पश्चादेव भवति। अतः कार्यं सत् नास्ति।
यतो हि कार्यं कदाचित् विनश्यति किंतु कारणस्य विनाशो न भवति अतः कारणमेव सत् वर्तते। कारणं न्यायशास्त्रे त्रिधा प्रतिपादितं समवायिकारणं असमवायिकारणं निमित्तकारणं च। समवायिकारणं कार्ये समवायसंबंधेन तिष्ठति समवायस्तु अयुत्सिद्धयो संबंधो भवति अयमेव अविनाभावोपि कथ्यते। असमवायिकारणं समवायिकारणस्य समवायिकारणे प्रत्यासन्नं भवति यथा पटतन्तुषु तन्तुरूपं पटं प्रति असमवायिकारणं भवति। किन्तु तन्तुपटयोः सम्बन्धे समवायिकारणं स्वीक्रियते। निमित्तकारणं तु संयोगसम्बन्धेन भवति यथा भेरिदण्डयोः संयोगे भेरिं प्रति दण्डं निमित्तकारणम् अस्ति। इमानि त्रीणि कारणानि षट्सु एव पदार्थेषु भवति अभावपदार्थे तु केवलं निमित्तकारणमेव तिष्ठति। न्यायदर्शने ईश्वर विचार है। न्यायशास्त्रीय दृष्टिकोणेन अपि ईश्वर एव जगतः कर्ता अस्ति। अन्यदर्शनानाम् अपेक्षया न्याये ईश्वरस्य स्पष्टा मान्यता वर्तते। न्यायशास्त्रस्य आचार्येण उदयनेन स्वरचनायां न्यायकुसुमाञ्जलौ ईश्वरसिद्धये बहवः तर्काः प्रस्तुताः। तदाधारेण लोकप्रसिद्धाया अलौकिकायाः शक्तेस्वरूपे अनेकरूपाणि लोकस्वीकृतानि एव न सन्ति अपि तु पूज्यान्यपि वर्तन्ते। उदयनाचार्येण ईश्वरसिद्धये अधोलिखिता युक्तयः प्रदत्ता। घटादिकार्याणां यथा लोके अवश्यमेव कश्चित् कर्ता भवति तथैव जगद्रूपिणः कार्यस्य कर्तापि अवश्यं स्यात्। प्रसृयकाले सृष्टिरियं परमाणुरूपे अवस्थिता भवति। यदा पुनः सृष्टिर्भवति तदा परमाणूनां द्वयमुखैः सह संयोगं कश्चित् चेतन एव कर्तुं शक्नोति। स च ईश्वरातिरिक्तः कश्चिन्न दृश्यते। जगतः किमपि अधिष्ठानम् अवश्यं स्यात् तदपि ईश्वरातिरिक्तं न भवितुं शक्नोति। जगति कलाकौशलयोः आरभ्य कर्तापि ईश्वरः एव प्रतीयते नान्यः कश्चित्। वेदानां कर्तृत्वेनापि ईश्वरस्य सत्ता स्वीकर्तुं शक्यते। ईश्वरस्य अस्तित्वं शास्त्रसम्मतमपि अस्ति अपेक्षा बुद्ध्यापि ईश्वरस्य अस्तित्वं सिद्धयति।